हरिः ओम्। अस्य श्रीलक्ष्मीनृसिंहदिव्यसहस्रनामस्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मीनृसिंहो देवता क्ष्रौं इति बीजं श्रीं इति शक्तिः नखदंष्ट्रायुधायेति कीलकम्। मन्त्रराजश्रीलक्ष्मीनृसिंहप्रीत्यर्थे जपे विनियोगः। ध्यानम् सत्यज्ञानसुखस्वरूपमबलं क्षीराब्धिमध्यस्थितं योगारूढमतिप्रसन्नवदनं भूषासहस्रोज्ज्वलं त्र्यक्षं चक्रपिनाकसाभयकरान् बिभ्राणमर्कच्छविं छत्रीभूतपणीन्द्रबिन्दुधवलं लक्ष्मीनृसिंहं भजे। लक्ष्मीचारुकुचद्वन्द्वकुङ्कुमाङ्कितवक्षसे नमो नृसिंहनाथाय सर्वमङ्गलमूर्तये। उपास्महे नृसिंहाख्यं ब्रह्मवेदान्तगोचरं भूयोल्लासितसंसारच्छेदहेतुं जगद्गुरुम्। उपास्महे नृसिंहाख्यं ब्रह्मवेदान्तगोचरं भूयोल्लासितसंसारच्छेदहेतुं जगद्गुरुम्। ब्रह्मोवाच। ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे वज्रदेहाय वज्राय नमो वज्रनखाय च। ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे वज्रदेहाय वज्राय नमो वज्रनखाय च। वासुदेवाय वन्द्याय वरदाय वरात्मने वरदाभयहस्ताय वराय वररूपिणे वरेण्याय वरिष्ठाय श्रीवराय नमो नमः। प्रह्लादवरदायैव प्रत्यक्षवरदाय च। परात्पराय पाराय पवित्राय पिनाकिने पावनाय प्रसन्नाय पासिने पापहारिणे पुरुष्टुताय पुण्याय पुरुहूताय ते नमः। तत्पुरुषाय तद्ध्याय पुराणपुरुषाय च। पुरोधसे पूर्वजाय पुष्कराक्षाय ते नमः। पुष्पहासाय हासाय महाहासाय स्याङ्गिने। सिंहराजाय सिंहाय जगद्वन्द्याय ते नमः। अट्टहासाय रोषाय ज्वालाहासाय ते नमः। भूतावासाय भासाय श्रीनिवासाय खड्गिने। खड्गजिह्वाय सिंहाय खड्गवासाय ते नमः। नमो मूलाधिवासाय धर्मवासाय धन्विने। धनञ्जयाय धन्याय नमो मृत्युञ्जयाय च। शुभञ्जयाय सूत्राय नमः शत्रुञ्जयाय च। निरञ्जनाय वीराय निर्गुणाय गुणात्मने। निष्प्रपञ्चाय निर्वाणप्रदाय निबिडाय च। निरालम्बाय नीलाय निष्कलाय कलात्मने। निमेषाय निबन्धाय निमेषगमनाय च। निर्द्वन्द्वाय निराशाय निश्चयाय निजाय च। निर्मलाय निदानाय निर्मोहाय निराकृते। नमो नित्याय सत्याय सत्कर्मनिरताय च। सत्यध्वजाय मुञ्जाय मुञ्जकेशाय केशिने। हरिकेशाय केशाय गुडाकेशाय वै नमः। सुकेशायोर्ध्वकेशाय केशिसंहारकाय च। जलेशाय स्थलेशाय पद्मेशायोग्ररूपिणे। पुष्पेशाय कुलेशाय केशवाय नमो नमः। सूक्तिकर्णाय सूक्ताय रक्तजिह्वाय रागिणे। दीप्तरूपाय दीप्ताय प्रदीप्ताय प्रलोभिने। प्रसन्नाय प्रबोधाय प्रभवे विभवे नमः। प्रभञ्जनाय पान्धाय प्रमाया प्रतिमाय च। प्रकाशाय प्रतापाय प्रज्वलायोज्ज्वलाय च। ज्वालामालास्वरूपाय ज्वालाजिह्वाय ज्वालिने। महाज्वालाय कालाय कालमूर्तिधराय च। कालान्तकाय कल्पाय कलनाय कलाय च। कालचक्राय चक्राय षट्चक्राय च चक्रिणे। अक्रूराय कृतान्ताय विक्रमाय क्रमाय च। कृत्तिने कृत्तिवासाय कृतज्ञाय कृतात्मने। सङ्ग्रमाय च क्रुद्धाय कान्तलोकत्रयाय च। अरूपाय सुरूपाय हरये परमात्मने। अजेयाय आदिदेवाय अक्षयाय क्षयाय च। अघोराय सुघोराय घोरघोरतराय च। नमोऽस्तु घोरवीर्याय लसद्घोराय ते नमः। घोराध्यक्षाय दक्षाय दक्षिणार्हाय शम्भवे। अमोघाय गुणौघाय अनघायाघहारिणे मेघनादाय नाथाय तुभ्यं मेघात्मने नमः। मेघवाहनरूपाय मेघश्यामाय मालिने व्यालयज्ञोपवीताय व्याघ्रदेहाय ते नमः। व्याघ्रपादाय ते व्याघ्रकर्मणे व्यापकाय च विकटास्याय वीर्याय विष्टरस्रवसे नमः। विकीर्णनखदंष्ट्राय नखदंष्ट्रायुधाय च विश्वक्सेनाय सेनाय विह्वलाय बलाय च। विरूपाक्षाय वीराय विशेषाक्षाय साक्षिणे वीतशोकाय वित्ताय विस्तीर्णवदनाय च। विधानाय विधेयाय विजयाय जयाय च विबुधाय विभावाय नमो विश्वम्भराय च। वीतरागाय विप्राय विटङ्गनयनाय च विपुलाय विनीताय विश्वयोने नमो नमः। विडम्बनाय वित्ताय विश्रुताय विमोचये विह्वलाय विवादाय नमो व्याहृतये नमः। विलासाय विकल्पाय महाकल्पाय ते नमः। बहुकल्पाय कल्पाय कल्पातीताय शिल्पिने। कल्पनाय स्वरूपाय फणितल्पाय वै नमः। तटित्प्रभाय तार्क्ष्याय तरुणाय तपस्विने। तपनायान्तरिक्षाय तापत्रयहराय च तारकाय तमोघ्नाय तत्त्वाय च तपस्विने। तक्षकाय तनुत्राय तटिते तरलाय च शतरूपाय शान्ताय शतधारयते नमः। शतपत्राय ताक्षाय स्थितये शान्तमूर्तये शतक्रतुस्वरूपाय शाश्वताय शतात्मने। नमः सहस्रशिरसे सहस्रवदनाय च सहस्राक्षाय देवाय दिशश्रोत्राय ते नमः। नमः सहस्रजिह्वाय महाजिह्वाय ते नमः। सहस्रनामधेयाय सहस्रजठराय च। सहस्रबाहवे तुभ्यं सहस्रचरणाय च सहस्रार्कप्रकाशाय सहस्रायुधधारिणे। नमस्थूलाय सूक्ष्माय सुसूक्ष्माय नमो नमः। सुक्षीणाय सुभिक्षाय सूराध्यक्षाय शौरिणे। धर्माध्यक्षाय धर्माय लोकाध्यक्षाय वै नमः। प्रजाध्यक्षाय शिक्षाय विपक्षक्षय मूर्तये। कालाध्यक्षाय तीक्ष्णाय मूलाध्यक्षाय ते नमः। अधोक्षजाय मित्राय सुमित्रवरुणाय च। शत्रुघ्नाय अविघ्नाय विघ्नकोटिहराय च। रक्षोघ्नाय मधुज्ञाय भूतज्ञाय नमो नमः। भूतपालाय भूताय भूतावासाय भूतिने। भूतभेतालघाताय भूताधिपतये नमः। भूतग्रहविनाशाय भूतसंयमिने नमः। महाभूताय भृगवे सर्वभूतात्मने नमः। सर्वारिष्टविनाशाय सर्वसम्पत्कराय च। सर्वाधाराय सर्वाय सर्वार्तिहरये नमः। सर्वदुःखप्रशान्ताय सर्वसौभाग्यदायिने। सर्वज्ञायाप्यनन्ताय सर्वशक्तिधराय च। सर्वैश्वर्यप्रदात्रे च सर्वकार्यविधायिने। सर्वज्वरविनाशाय सर्वरोगापहारिणे। सर्वाभिचारहन्त्रे च सर्वोत्पातविघातिने। पिङ्गाक्षायैकशृङ्गाय द्विशृङ्गाय मरीचये। बहुशृङ्गाय शृङ्गाय महाशृङ्गाय ते नमः। माङ्गल्याय मनोज्ञाय मन्तव्याय महात्मने। महादेवाय देवाय मातुलुङ्गधराय च। महामाया प्रसूताय मायिने जलशायिने। महोदराय मन्दाय मदनाय मदाय च। मधुकैटभहन्त्रे च माधवाय मुरारये। महावीर्याय धैर्याय चित्रवीर्याय ते नमः। चित्रकर्माय चित्राय नमस्ते चित्रभानवे। मायातीताय मायाय महावीराय ते नमः। महातेजाय बीजाय तेजोधाम्ने च बीजिने। तेजोमय नृसिंहाय तेजसां निधये नमः। महादंष्ट्राय दंष्ट्राय नमः पुष्टिकराय च। सिपिविष्टाय पुष्टाय तुष्टये परमेष्टिने। विशिष्टाय च शिष्टाय गरिष्ठायेष्ठदायिने। नमो ज्येष्ठाय श्रेष्ठाय तुष्टायामिततेजसे। अष्टाङ्गन्यस्तरूपाय सर्वदुष्टान्तकाय च। वैकुण्ठाय विकुण्ठाय केशिकण्ठाय कण्ठिने। कण्ठीरवाय लुण्ठाय निःशठाय हठाय च। सत्त्वोद्रिक्ताय कृष्णाय रजोद्रिक्ताय वेधसे तमोद्रिक्ताय रुद्राय ऋग्यजुस्साममूर्तये। ऋतुध्वजाय राजाय मन्त्रराजाय मन्त्रिणे त्रिनेत्राय त्रिवर्गाय त्रिधाम्ने च त्रिशूलिने। त्रिकालज्ञानरूपाय त्रिदेहाय त्रिधात्मने नमस्त्रिमूर्तिवन्द्याय त्रितत्त्वज्ञानिने नमः। अक्षोभ्याय निरुद्धाय अप्रमेयाय भासवे अमृताय अनन्ताय अमितायामराय च। अपमृत्युविनाशाय अपस्मारविघातिने अन्नदायान्नरूपाय अन्नायान्नभुजे नमः। आद्याय निरवद्याय वेद्यायाद्भुतकर्मणे सद्यो जाताय सन्ध्याय वैद्युताय नमो नमः। विद्यातीताय शुद्धाय रागातीताय रागिणे योगीश्वराय योगाय गोहिताय गवाम्पते। गन्धर्वाय गभीराय गर्जितायोर्जिताय च पर्जन्याय प्रवृद्धाय प्रधानपुरुषाय च। पद्माभाय सुनाभाय पद्मनाभाय भासिने पद्मनेत्राय पद्माय पद्मायाः पतये नमः। पद्मोदराय पूताय पद्मकल्पोद्भवाय च नमो हृत्पद्मवासाय भूपद्मोद्धरणाय च। शब्दब्रह्मस्वरूपाय ब्रह्मरूपधराय च ब्रह्मणे ब्रह्मरूपाय ब्रह्मनेत्रे नमो नमः। ब्रह्मादये ब्राह्मणाय ब्रह्म ब्रह्मात्मने नमः। सुब्रह्मण्याय देवाय ब्रह्मण्याय त्रिवेदिने। परब्रह्मस्वरूपाय पञ्चब्रह्मात्मने नमः। नमस्ते ब्रह्मशिरसे तथा स्वशिरसे नमः। अधर्वशिरसे नित्यम् असनिप्रतिमाय च नमस्ते तीक्ष्णदंष्ट्राय लोलाय ललिताय च। लावण्याय पवित्राय नमस्ते भासकाय च। लक्षणज्ञाय लक्षाय लक्षणाय नमो नमः। रसद्वीपाय दीप्ताय विष्णवे प्रभविष्णवे वृष्णिमूलाय कृष्णाय श्रीमहाविष्णवे नमः। पश्यामि त्वां महासिंहं हारिणं वनमालिनं किरीटिनं कुण्डलिनं सर्वगं सर्वतोमुखम्। सर्वतः पाणिपादोरुं सर्वतोक्षिशिरोमुखं सर्वेश्वरं सदा तुष्टं सत्यस्थं समरप्रियम्। बहुयोजनविस्तीर्णं बहुयोजनमायतं बहुयोजनहस्ताङ्घ्रिं बहुयोजननासिकम्। महारूपं महावक्त्रं महादंष्ट्रं महाभुजं महानादं महारौद्रं महाकायं महाबलम्। आनाभेर्ब्रह्मणो रूपमागणाद्वैष्णवं वपुः आशीर्षाद्रुद्रमीशानं तदग्रे सर्वतः शिवम्। नमोऽस्तु नारायण नारसिंह नमोऽस्तु नारायण वीरसिंह नमोऽस्तु नारायण क्रूरसिंह नमोऽस्तु नारायण दिव्यसिंह नमोऽस्तु नारायण व्याघ्रसिंह नमोऽस्तु नारायण पुच्छसिंह नमोऽस्तु नारायण पूर्णसिंह नमोऽस्तु नारायण रौद्रसिंह। नमो नमो भीषण भद्रसिंह नमो नमो विज्ज्वलनेत्रसिंह नमो नमो ब्रह्मितभूतसिंह नमो नमो निर्मलचित्तसिंह नमो नमो निर्जितकालसिंह नमो नमो कल्पितकल्पसिंह नमो नमो कामदकामसिंह नमो नमस्ते भुवनैकसिंह। भविष्णुस्त्वं सहिष्णुस्त्वं भ्राजिष्णुर्विष्णुरेव च पृथ्वीत्वमन्तरिक्षस्त्वं पर्वतारण्यमेव च। कलाकाष्ठादिलिप्तिस्त्वं मुहूर्तप्रहराधिकम् अहोरात्रं त्रिसन्ध्यं च पक्षमासस्तु वत्सरम्। युगादिर्युगभेदस्त्वं संयोगो युगसन्धयः नित्यं नैमित्तिकं दैवं महाप्रलयमेव च। करणं कारणं कर्ता भर्ता हर्ता हरिस्वराट् सत्कर्ता सत्कृतिर्गोप्ता सच्चिदानन्दविग्रहः। प्राणस्त्वं प्राणिनां प्रत्यगात्मा त्वं सर्वदेहिनां सुज्योतिस्त्वं परं ज्योतिः आत्मज्योतिः सनातनः। ज्योतिर्लोकस्वरूपस्त्वं ज्योतिर्ज्ञो ज्योतिषां पतिः स्वाहाकारस्वधाकारो वषट्कारः कृपाकरः। हन्ताकारो निराकारो वेदाकारश्च शङ्करः अकारादिक्षकारान्तः ओङ्कारो लोककारकः। एकात्मा त्वमनेकात्मा चतुरात्मा चतुर्भुजः चतुर्मूर्तिश्चतुर्दंष्ट्रश्चतुर्वेदमयोत्तमः। लोकप्रियो लोकगुरुर्लोकेशो लोकनायकः लोकसाक्षी लोकपतिः लोकात्मा लोकलोचनः। लोकाधारो बृहल्लोको लोकालोकमयो विभुः। लोककर्ता महाकर्ता कृतकर्ता कृतागमः। अनादिस्त्वमनन्तस्त्वमभूतो भूतविग्रहः स्तुतिस्तुत्यस्तव प्रीतः स्तोता नेता नियामकः। त्वं गतिस्त्वं मतिर्मह्यं पिता माता गुरुः सखा सुहृदश्चाप्तरूपस्त्वं त्वां विना नात्र मे गतिः। नमस्ते मन्त्ररूपाय अस्त्ररूपाय ते नमः। बहुरूपाय रूपाय पञ्चरूपधराय च। भद्ररूपाय रूपाय योगरूपाय योगिने समरूपाय योगाय योगपीठस्थिताय च। योगगम्याय सौम्याय ध्यानगम्याय ध्यायिने ध्येयगम्याय धाम्ने च धामाधिपतये नमः। धराधराय धर्माय धारणाभिरताय च नमो धात्रे विधात्रे च सन्धात्रे च धराय च। दामोदराय दान्ताय दानवान्तकराय च नमः संसारवैद्याय भेषजाय नमोऽस्तु ते। सीरध्वजाय सीराय वाताय प्रतिमाय च सारस्वताय संसारनाशनाय क्षमालिने। असिचर्मधरायैव षट्कर्मनिरताय च विकर्माय सुकर्माय परकर्मविघातिने। सुकर्मणे मन्मथाय नमो मर्माय मर्मिणे करिचर्मवसानाय कराळवदनाय च। कवये पद्मगर्भाय भूगर्भाय कृपानिधे ब्रह्मगर्भाय गर्भाय बृहद्गर्भाय दुर्जटे। नमस्ते विश्वगर्भाय श्रीगर्भाय जितारये नमो हिरण्यगर्भाय हिरण्यकवचाय च। हिरण्यवर्णदेहाय हिरण्याक्षविनाशिने हिरण्यकनिहन्त्रे च हिरण्यनयनाय च। हिरण्यरेतसे तुभ्यं हिरण्यवदनाय च नमो हिरण्यशृङ्गाय शृङ्गाय च शृङ्गिणे। भैरवाय सुकेशाय भीषणायान्त्रमालिने चण्डाय तुण्डमालाय नमो दण्डधराय च। अखण्डतत्त्वरूपाय कमण्डलुधराय च नमस्ते चण्डसिंहाय सत्यसिंहाय ते नमः। नमस्ते श्वेतसिंहाय पीतसिंहाय ते नमः। नीलसिंहाय नीलाय रक्तसिंहाय ते नमः। नमो हरिद्रसिंहाय धूम्रसिंहाय ते नमः। मूलसिंहाय मूलाय बृहत्सिंहाय ते नमः। पातालस्थितसिंहाय। नमः पर्वतवासिने। नमो जलस्थसिंहाय अन्तरिक्षस्थिताय च। कालाग्निरुद्रसिंहाय चण्डसिंहाय ते नमः। अनन्तजिह्वसिंहाय अनन्तगतये नमः। नमोऽस्तु वीरसिंहाय बहुसिंहस्वरूपिणे। नमो विचित्रसिंहाय नारसिंहाय ते नमः। अभयङ्करसिंहाय नरसिंहाय ते नमः। सप्ताब्धिमेकलायैव सप्तसामस्वरूपिणे। सप्तधातुस्वरूपाय सप्तच्छन्दोमयाय च। सप्तलोकान्तरस्थाय सप्तस्वरमयाय च। सप्तार्चीरूपदंष्ट्राय सप्तास्वरधरूपिणे। स्वच्छाय स्वच्छरूपाय स्वच्छन्दाय नमो नमः। श्रीवत्साय सुवेशाय श्रुतये श्रुतमूर्तये। शुचिस्रवाय सूराय सुभोगाय सुधन्विने। शुभ्राय सुरनाथाय सुलभाय शुभाय च। सुदर्शनाय सूक्ताय निरुक्ताय नमो नमः। सुप्रभावस्वभावाय भवाय विभवाय च। सुशाखाय विशाखाय सुमुखाय सुखाय च। सुनखाय सुदंष्ट्राय सुरधाय सुधाय च। नमः खट्वाङ्गहस्ताय खेटमुद्गरपाणये। साङ्ख्याय सुरमुख्याय प्रख्यातप्रभवाय च। खगेन्द्राय मृगेन्द्राय नगेन्द्राय ध्रुवाय च। नागकेयूरहाराय नागेन्द्रायाघमर्दिने। नदीवासाय नागाय नानारूपधराय च। नागेश्वराय नग्नाय नमिताय अमिताय च। नागान्तकरधायैव नरनारायणाय च। नमो मत्स्यस्वरूपाय कच्छपाय नमो नमः। नमो यज्ञवराहाय श्री नृसिंहाय ते नमः। विक्रमाक्रान्तलोकाय वामनाय महोजसे। नमो भार्गवारामाय रावणान्तकराय च। नमस्ते बलरामाय कंसप्रध्वंसकारिणे। बुद्धाय बुद्धरूपाय तीक्ष्णरूपाय कल्किने। आत्रेयायाग्निनेत्राय कपिलाय द्विजाय च। क्षेत्राय पशुपालाय पशुवक्त्राय ते नमः। गृहस्थाय वनस्थाय यतये ब्रह्मचारिणे। स्वर्गापवर्गदात्रे च तद्भोक्त्रे च मुमुक्षवे। सालग्रामनिवासाय क्षीराब्धिनिलयाय च। श्रीशैलाद्रिनिवासाय शैलवासाय ते नमः। योगिहृत्पद्मवासाय महाहंसाय ते नमः। गुहावासाय गुह्याय गुप्ताय गुरवे नमः। नमो मूलाधिवासाय नीलवस्त्रधराय च पीतवस्त्रधरायैव रक्तवस्त्रधराय च रक्तमाल्यविभूषाय रक्तगन्धानुलेपिने धुरन्धराय धूर्ताय दुर्गमाय धुराय च दुर्मदाय दुरन्ताय दुर्धराय नमो नमः। दुर्निरीक्षाय दीप्ताय दुर्धर्षाय ध्रुमाय च दुर्भेदाय दुराशाय दुर्लभाय नमो नमः। दृप्ताय दीप्तवक्त्राय उद्धृताय नमो नमः। उन्मत्ताय प्रमत्ताय नमो दैत्यारये नमः। रसङ्गाय रसेशाय आकर्णनयनाय च वन्द्याय परिवेशाय रध्याय रसिकाय च ऊर्ध्वास्यायोर्ध्वदेहाय नमस्ते चोर्ध्वरेतसे। पद्मप्रध्वंसिकान्ताय शङ्खचक्रधराय च गदापद्मधरायैव पञ्चबाणधराय च कामेश्वराय कामाय कामरूपाय कामिने नमः। कामविहाराय कामरूपधराय च सोमसूर्याग्निनेत्राय सोमपाय नमो नमः। नमः सोमाय वामाय वामदेवाय ते नमः। सामस्वराय सौम्याय भक्तिगम्याय ते नमः। कूष्माण्डगणनाथाय सर्वश्रेयस्कराय च भीष्माय भीकरायैव भीम विक्रमणाय च मृगग्रीवाय जीवाय जिताय जितकासिने जटिने जामदग्न्याय नमस्ते जातवेदसे। जपाकुसुमवर्णाय जप्याय जपिताय च जरायुजायाण्डजाय स्वेदजायोद्भिदाय च जनार्दनाय रामाय जाह्नवीजनकाय च जराजन्मविदूराय प्रद्युम्नाय प्रबोधिने रौद्रजिह्वाय रुद्राय वीरभद्राय ते नमः। छिद्रूपाय समुद्राय कद्रुद्राय प्रचेतसे इन्द्रियायेन्द्रियज्ञाय नम इन्द्रानुजाय च अतीन्द्रियाय सान्द्राय इन्दिरापतये नमः। ईशानाय च ईड्याय ईप्सिताय इनाय च व्योमात्मने च व्योम्ने च नमस्ते व्योमकेशिने। व्योमोद्धराय च व्योमवक्त्राय असुरघातिने नमस्ते व्योमदंष्ट्राय व्योमावासाय ते नमः। सुकुमाराय माराय सिंसुमाराय ते नमः। विश्वाय विश्वरूपाय नमो विश्वात्मकाय च ज्ञानात्मकाय ज्ञानाय विश्वेशाय परात्मने। एकात्मने नमस्तुभ्यं नमस्ते द्वादशात्मने चतुर्विंशतिरूपाय पञ्चविंशतिमूर्तये। षड्विंशकात्मने नित्यं सप्तविंशतिकात्मने धर्मार्थकाममोक्षाय विमुक्ताय नमो नमः। भावशुद्धाय साध्याय सिद्धाय शरभाय च प्रबोधाय सुबोधाय नमो बुद्धिप्रदाय च। स्निग्धाय च विदग्धाय मुग्धाय मुनये नमः। प्रियस्रवाय श्राव्याय सुश्रवाय श्रवाय च। ग्रहेशाय महेशाय ब्रह्मेशाय नमो नमः। श्रीधराय सुतीर्थाय हयग्रीवाय ते नमः। उग्राय चोग्रवेगाय उग्रकर्मरताय च उग्रनेत्राय व्यग्राय समग्रगुणशालिने। बालग्रहविनाशाय पिशाचग्रहघातिने दुष्टग्रहनिहन्त्रे च निग्रहानुग्रहाय च। वृषध्वजाय वृष्ण्याय वृषभाय वृषाय च उग्रस्रवाय शान्ताय नमस्रुतिधराय च। नमस्ते देवदेवेश नमस्ते मधुसूदन नमस्ते पुण्डरीकाक्ष नमस्ते दुरितक्षया। नमस्ते करुणासिन्धो नमस्ते समतिञ्जयः नमस्ते नारसिंहाय नमस्ते गरुडध्वजा। यज्ञध्वज नमस्तेस्तु कालध्वज जयध्वज अग्निनेत्र नमस्तेस्तु नमस्ते ह्यमरप्रिया। सिंहनेत्र नमस्तेस्तु नमस्ते भक्तवत्सल धर्मनेत्र नमस्तेस्तु नमस्ते करुणाकरा। पुण्यनेत्र नमस्तेस्तु नमस्ते अभीष्टदायका नमो नमस्ते जयसिंहरूपा नमो नमस्ते नरसिंहरूपा। नमो नमस्ते नरसिंहरूपा नमो नमस्ते रणसिंहरूपा नमो नमस्ते गुरुसिंहरूपा नमो नमस्ते लघुसिंहरूपा। स्मृत्वा सकृन्नृसिंहन्तु मुच्यते सर्वकिल्बिषैः बहुनात्र किमुक्तेन स्मृत्वा तं शुद्धमानसः। यत्र यत्र चरेन्मर्त्यः नृसिंहः तत्र गच्छति गच्छन् तिष्ठन् स्वपन् मर्त्यः जाग्रच्चापि ग्रसन्नपि। नृसिंहेति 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 सदा स्मरन् पुमान् न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। सर्वमन्त्रमयं तापत्रयोपशमनं परं सर्वार्थसाधनं दिव्यं किं भूय श्रोतुमिच्छसि। इति श्रीलक्ष्मीनृसिंहसहस्रनामस्तोत्रम् समाप्तम्।